अभिवादये। अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। देशस्य वक्फ बोर्ड इत्येतेन पारदर्शिता सम्बद्धं वक्फ संशोधन विधेयकं गतरात्रौ लोकसभया पारितं गतम्। विधेयकपक्षे 88,200 अथ विपक्षे 32,200 मतानि प्राप्तानि। अद्य तावत् राज्यसभायाम् उपस्थापितं भवेत् एतत् विधेयकम्। मणिपुरे राष्ट्रपतिशासनम् अवलम्ब्य लोकसभायां प्रस्तावः पारितः अभवत्। गृहमन्त्री अमित शाह उक्तवान्, आरक्षणेन सम्बद्धे विवादे उच्चन्यायालयस्य निर्णयेन सञ्जाता जातीया हिंसा परं स्थितिः साम्प्रतं सन्तोषप्रदा नियन्त्रणे च। प्रधानमन्त्री नरेन्द्र मोदी द्विदिनात्मिकीं यात्राम् उद्दिश्य थाईलैंड श्रीलंका यात्रायै प्रस्थितः। बिम्स्टेक शिखर सम्मेलने असौ करिष्यति सहभागितां। बिम्स्टेक देशैः समं सामुद्रिक परिवहन सन्धित्रयं भविष्यन्ति हस्ताक्षरितं। तावत् थाईलैंड प्रधानमन्त्रिणा समम् अपि भविष्यति प्रधानमन्त्रिणः मोदिनः द्विपक्षस्तरीया वार्ता। संयुक्त राज्य अमेरिकीय राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य पक्षतः अनेकेषु देशेषु प्रत्युत्तर प्रदानपरा शुल्क घोषणा। 10-49% यावत् वाणिज्यिक कर प्रवर्तनेन वैश्विकार्थव्यवस्थायां संयुक्त राज्य अमेरिका देशस्य भूमिकाम् आलक्ष्य जायमानाः सन्ति प्रश्नाः। अथ भारतीय क्रिकेट नियंत्रण मंडलेन अनुष्ठास्यमानस्य गृहगतस्य क्रीडासत्रस्य कृता घोषणा। अक्टोबर मासे वेस्ट इंडीज दलं विरुध्य निकष स्पर्धा श्रृंखलां खेलिष्यति भारतम्। तत्रैव नवंबर मासे भविष्यति दक्षिणाफ्रिका दलेन समं स्पर्धा। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य द्विदिनात्मिकीं यात्राम् उद्दिश्य थाईलैंड देशस्य बैंकॉक नगरं प्रति प्रस्थितः। तावत् प्रधानमन्त्री मोदी शुक्रवासरे आयोजयिष्यमाणे षष्ठे बिम्स्टेक इत्येतत् समूहवर्तिदेशानां शिखरोपवेशने सहभागितां समाचरिष्यति। एतस्य उपवेशनस्य अध्यक्षतां थाईलैंड देशः करोति। अवधेयास्पदमेतत् यत् थाईलैंड देशस्य प्रधानमन्त्रिणः आमन्त्रणं स्वीकृत्य प्रधानमन्त्री मोदी अत्र उपवेशने भागं गृह्णाति। अत्रान्तरे प्रधानमन्त्री मोदी बिम्स्टेक देशैः समं सामुद्रिक परिवहन सन्धिपत्रे हस्ताक्षरं करिष्यति। शिखर सम्मेलनावधौ 63,200तमाब्दीकः बैंकॉक संकल्पः अपि अभ्युपगतः भवेत्। अल्पसंख्यक प्रकरण मंत्री किरेन रिजिजू इत्यसौ ह्यः लोकसभायाम् ऐषमः वक्फ संशोधन विधेयकं चर्चार्थम् उपन्यस्तवान्। विधेयकमेतत् समाश्रित्य 8 होरावधिका सुदीर्घा चर्चा तावत् ह्यः लोकसभायां ह्यस्तनमध्याह्नादेव आरब्धा। वस्तुतः एतस्य विधेयकस्य संसदि सर्वतः अभ्युपगमे सति वक्फ बोर्ड इत्येतदधीनं सम्पत्तिजातं विधिपरिध्यन्तरहितम् आनीतं भवेत्। केन्द्रीय मंत्री किरेन रिजिजू इत्यसौ अवदत् यत् यदि अस्माभिः एतस्मिन् विधेयके संशोधनं न अकरिष्यत् तर्हि वक्फ बोर्ड इत्यस्य अधीने साधिकारवचनोपन्यासेन संसद भवनमपि आगतम् अभविष्यत्। ये संशोधन लेके नहीं आते तो जिस सदन में हम बैठे हैं ये पार्लियामेंट बिल्डिंग इसको भी क्लेम किया जा रहा था। एयरपोर्ट बसंत विहार और अगर नरेंद्र मोदी जी का सरकार नहीं आते, अगर यूपीए का सरकार कंटिन्यू रहता तो क्या क्या बिल्डिंग को डी नोटिफाई किया जाना था। 123 प्रॉपर्टी को तो डी नोटिफाई किया। मैं रिकॉर्ड में कह रहा हूं, अपने मन से कुछ नहीं कह रहा हूं, मैं ऑफिशियल रिकॉर्ड का बात बता रहा हूं अध्यक्ष महोदय। गृहमन्त्री अमित शाहः लोकसभायां वक्फ संशोधन विधेयक विषये विशिष्य ज्ञापितवान्। असौ अवदत् यत् एतत् विधेयकं पूर्वत्र संयुक्त संसदीय समित्यै प्रदत्तम्। अस्माकं समितिः कांग्रेस दल संघटितया समित्या सदृशी नास्ति इति। तदनुसारेण अस्मत्संघटिता समितिः लोकतान्त्रिकी या विचारमन्थन समाश्रिता। कांग्रेस दलीय युगे तु समिति तथाविधा भवति स्म या केवलं विनिर्णायकं मुद्रास्थापनं करोति स्म इति।
गृहमन्त्री न्यरूपयत् यत् अस्माकं समितिः चर्चां करोति, ततः चर्चायाः आधारेण पुनरपि विचारयति, यदि आवश्यकं तर्हि परिवर्तनमपि करोति इति। उत्तरप्रदेशस्य संस्कृतिविभागीयस्य अन्ताराष्ट्रियरामायणवैदिकशोधसंस्थानस्य उत्तरप्रदेशस्य पर्यटनविभागस्य अथ च केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीरणवीरपरिसरस्य संयुक्ततत्त्वावधाने जम्मूनगरे ह्यः अन्ताराष्ट्रियरामायणसम्मेलनम् आयोजितम् अभवत्, यत्र जम्मूकश्मीरस्थशारदापीठीयशङ्कराचार्यस्य अमृतानन्ददेवतीर्थवर्यस्य विशेषसन्निधौ विश्वकल्याणकारकत्वं सततमेव रामतत्त्वम् इत्येतं विषयमाश्रित्य चर्चादिकं प्रवृत्तम् अभवत्। चर्चासत्रस्य एतस्य अध्यक्षतां निर्वहन् श्रीरणवीरपरिसरस्य निदेशकः प्रोफेसर श्रीधरमिश्रवर्यः रामादिवत् वर्तितव्यं न रावणादिवत् इति विशेषतः प्रतिपादितवान्। एतादृशः कार्यक्रमः यदि केन्द्रीय विश्वविद्यालयस्य सर्वेष्वपि परिसरेषु आदर्शमहाविद्यालयेषु अथ च अन्यत्र समायोज्यते चेत् तदा नूनम् अस्माकं भारतीयसंस्कृतेः संवर्धनं प्रचारश्च भवितुम् अर्हति। यतोहि भगवतः रामस्य कृते यः आदर्शः अस्ति तदेव आदर्शः यदि जनानां कृते भवेत् चेत् तदा अस्माकं भारतं प्राचीनकालतः यथा गौरवमयम् आसीत् तथैव गौरवमयं भविष्यति। अतः शास्त्रेषु उच्यते रामादिवत् प्रवर्तितव्यं न रावणादिवत्। भगवता श्रीरामेण यः पन्था उपदिष्टाः सन्ति तेन पथा यदि अस्माभिर्गम्यते तदा नूनम् अस्माकं राष्ट्रस्य समुन्नतिः भारतीयसंस्कृतेश्च विकासः भवितुम् अर्हति। तद्दिनं दूरं नास्ति यत् यथा भारतं प्राचीनकाले विश्वगुरु इति ख्यातः आसीत् तथैव इदानीमपि विश्वगुरुत्वेन वयं प्राप्स्यामः इति। एतस्य रामायणसम्मेलनविशेषस्य संयोजकत्वं भजमानः डॉक्टर मदन मोहन झावर्यः सन्दिष्टवान् यत् रामायणसम्मेलनस्य एतादृशस्य आयोजनं न भारते एव प्रत्युत विदेशेषु अपि जायते। ईदृगायोजनानि वस्तुतः भारतीयसंस्कृतेः संस्कृतगतसमृद्धेः च स्वरूपोपस्थापकानि इति। सतां सद्भिः सङ्गः कथमपि पुण्येन भवति, साधूनां दर्शनं पुण्यम्। अतः एतादृशः कार्यक्रमः यदि न समायोज्यते तर्हि अस्माकं सन्ततिषु रामस्य यत् चरित्रम् अस्ति तस्य प्रचारः प्रसारः आचरणे भवितुं न अर्हति। अतएव इयं संस्कृतिः अस्माभिः संरक्षणीया, शास्त्रम् अस्माभिः संरक्षणीयं। न केवलं भारते अपि तु श्रीलङ्कायां भारतस्य 9 प्रदेशेषु अस्य कार्यक्रमस्य समायोजनं जातमस्ति। भविष्येपि अस्य कार्यक्रमस्य समायोजनं भविष्यति इति कामना अस्ति। अतः रामाय रामभद्राय रामचन्द्राय वेधसे श्रीरघुनाथनाथाय सीतायाः पतये नमः। अतः राष्ट्ररक्षणं रामायणस्य प्रचारः, अतः राष्ट्रस्य रक्षणं वेदस्य प्रसारः, राष्ट्ररक्षणं शास्त्रस्य प्रसारः। अतः एतदेव ध्येयम् अस्ति अस्य कार्यक्रमस्य। जम्मू केन्द्रीय विश्वविद्यालये तावत् सप्तसिन्धुक्षेत्रस्य इतिहासमवलम्ब्य साहित्यिकस्रोतसां तत्र प्राधान्यं महत्त्वं च ज्ञापयत् एकं विशिष्टं चर्चासत्रमायोजितं, यत्र तत्रत्यः कुलपतिः प्रोफेसर सन्दीप जैन वर्यः ऐतिहासगतानां तथ्यानाम् आलोडनं विशेषतः विधातव्यम्, अथ अध्यन्तर्जालादिषु अपि एतत् सम्बद्धा सामग्री शोधार्थिभिः एव तत्र आनेतव्या इत्येतत् सर्वम् असौ विज्ञापितवान्। फॉरेन की बहुत सी यूनिवर्सिटीज हैं जो रामायण और अन्य विषयों पे जो है बहुत ज़्यादा रिसर्च हो रही है, तो वहाँ से जैसा नैरेटिव बनेगा, अब जैसे आर्यन थ्योरी की बात कर लें, किसी भी थ्योरी की बात कर लें, जो नैरेटिव कहाँ से बन रहे हैं, डेटाबेस से बन रहे हैं। और धीरे धीरे आप देख रहे हैं ना, हर बच्चा क्या यूज़ कर रहा है, चैट जीपीटी यूज़ कर रहा है, डीप सीक यूज़ कर रहा है, तो फिर नैरेटिव कैसा बनेगा? जो कंटेंट ऑलरेडी डला हुआ है उसी को एनालिसिस करके रिजल्ट लिख लेगा। तो हमारे शोधार्थियों का एक बहुत बड़ा एक ज़रूरत है, और हमारे टीचर्स के भी एक बहुत बड़े योगदान की ज़रूरत है कि अच्छी क्वालिटी के रिसर्च पेपर लिखें जिसमें कंटेंट अच्छा हो, जो हमारी सभ्यता के बारे में बात कर सकें,
यदि इस तरह के हम रिसर्च पेपर लिखेंगे और उसके द्वारा वो डेटाबेस में जाएगा, ऑटोमेटिकली इस तरह के जो सर्च इंजन है वो उस तरह का आउटपुट निकालेंगे। देशे सर्वत्र नवरात्रपर्व आयोज्यमानं भवति। तावत् अद्य षष्ठी तिथिः अस्ति। अद्य कात्यायन्याः देव्याः स्मरणं सश्रद्धं जनाः कुर्वन्तः सन्ति। पूजनादिकं मन्दिरादिषु जायमानमस्ति। वस्तुतः एषा देवी दैत्यवधं विधाय धर्मस्थापनां कृतवती, या हि खलु व्रजमण्डलस्य अधिष्ठात्री देवीत्वेन अपि प्रतिष्ठितं गता। पश्यन्तु तावत् संस्कृतगतं स्तोत्रांशं शृण्वन्तु च सर्वे भवन्तः। भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषिता सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते कात्यायनसुते नमोऽस्तुते। एतेन सहैव वार्ता संस्करणमेतत् तावत् सम्पद्यते। अभिनववार्ताभिः सह पुनरपि उपस्थास्यामः। तावत् मङ्गलं भूयात्।